శ్రీవారి కళ్యాణ ఉత్సవం.
ब्रह्मणः द्वितीय परार्थे श्वेतवराहकल्पे वैवस्वत मन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे शकाब्दे मेरोः दक्षिणे पार्श्वे अस्मिन् वर्तमाने व्यावहारिक श्री आदिवराह क्षेत्रे वेंकटाचले अस्य देवदेवस्य भगवतो नारायणस्य श्रियःपतेः पुरुषोत्तमस्य श्रीभूमि नीला समेतस्य श्री श्रीनिवास स्वामिनः कल्याणोत्सवं कर्म अंगम मम గృహస్థులు వారి యొక్క గోత్రాన్ని మనసులో స్మరించుకోండి. వారి పేరు, ధర్మపత్ని పేరు, కుటుంబ సభ్యుల పేర్లు, అందరి పేర్లు మనసులో స్మరించుకుంటూ వారి వారి కోరికల్ని, ప్రార్థనని స్వామివారికి విన్నవించుకోవాల్సింది. సహ కుటుంబానాం సహ పరివారాణాం सह बांधवानां क्षेमस्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्याणां अभिवृद्ध्यर्थम उत्तरोत्तर कैंकर्याणां अभिवृद्ध्यर्थम श्री श्रीनिवास स्वामी करुणा कटाक्ष वीक्षण परिपूर्ण सिद्ध्यर्थम लोकक्षेमार्थम कल्याणोत्सवम आचार्य मुखेन अहं कारयिष्ये. सर्वं श्रीनिवासार्पणमस्तु.
श्रुतिस्मृतिरति पूर्णं शास्त्रकल्लोलसङ्कुलं विष्णुभक्तिदकं शुद्धं वन्दे श्रीघनोर्नवं प्राणानायम्याम् ॐ भूः ॐ स्वः ॐ माः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् देवो मा भोज्योतिरसामृतं ब्रह्म भूर्भुवस्वरम् अस्यां शोधौस्ते देवस्य भूतो नारायणस्य श्रियः पदेभ्योत्तमस्य श्रीभूनीलासमेतस्य श्री श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलपरिदिपरिस्नादि सर्वोवृत्तन्त्रपशुद्धत्वं शान्तत्वं सपुण्यावाचकर्मरिष्यन् आदौ निर्विज्ञानपरसमाप्यर्थं विश्वक्सेनाराधनं तदङ्गपूर्वे करकाराधनं करिष्ये ॐ धारासुप्तश्रमाण्येषु सरसरसर्वूर्देषु अपोभिरण्डन् पदिवादेश्ये गृणानुत्ताकं सरं शर्म इदमापस्वाश्वतमा शान्ता शान्तमा श्वाश्वतमा पूता पूतमा पुण्याः पुण्यतमा मेध्या मेद्धतमा मृतां तरसाः पूता ब्रह्म पवित्रेण पूता सूर्यस्तरस्मै आपो वायुं सर्वं विश्वाभूतान्यवः प्राणावाप पशवापो नमापो उदमाप सम्राडापो विराडाप स्वराडाप छन्दायुष्यापो ज्योतिषापो यजुषाप सत्यमाप सर्वादिवतापो भूर्भुवस्वरापो अस्मिन् कुम्भेऽङ्गा सरितनावाहयामि यथेषतं वृणे सहस्रमज्ञाः पाशाविदाः पुत्रा तेभ्यो निन्द्रस्वतात् विष्णुरिष्वे देवामुञ्चन्तमसुस्या वरुणमावाहयामि प्रेयसमावाहयामि रक्तां प्रदरमावाहयामि यादस्मदिवावाहयामि वरुणाय नमः वरुणस्येदमासनम् वरुणाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमार्घ्यं समर्पयामि एते प्लवस्त्रोत्रे आभरणोपयुक्तपुष्पगन्धधूपदीपालङ्कारार्थाः इमे अक्षताः सर्वोपचाराः सर्वतीर्थलं पुण्यं पावनं सर्वकारणं विष्णुपादोद्भवं शुद्धं सर्वमङ्गलदायिन करिष्यमाणसकर्मणा निर्विघ्नेन समाप्यर्थं विश्वक्सेनाराधनं करिष्ये विश्वक्सेनं चतुर्बाहुं शङ्खचक्रसमन्वितं ज्याब्धिं शृङ्केतुं सुस्पर्धवाहनं पूर्वाषाढोद्भवं देवं दक्षिणां समर्चयेत् आग्नेयो यस्माद्ददामि हेत्वाश्ये दातुं यथोत्सम्भोः वैराजन्ते सुतन्निधत्तां प्रेष्यां दिशोऽभुदानामनाधिः यामे स्थान् दातु ॐ भूः पद्माकारणरे विश्वक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि तत्पत्नीं सुतरतीमावाहयामि वामे ज्यामावाहयामि तत्पत्नीकिस्वक्सेनस्येदमासनं विश्वक्सेनाय नमः इदं पाद्यं समर्पयामि इदमाघ्यं समर्पयामि इदमाच्यं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि विश्वक्सेन स्मृतः राजा भगवान् सर्वकर्मणा तस्मान्यानुभासेत कर्मणान् विघ्नशान्तिः आरम्भे कर्मणान् पुष्टे विज्ञानान् परसमाप्य च कुर्यात् सपरिवारस्य विश्वक्सेनस्य पूजनं भगवद्भिरङ्गनाथः पुण्यः पुण्यां वाचयिष्ये ॐ वाच्यतां सुपुण्याहं करोमि कुरुष्व सुप्रोक्षितम् अस्तु प्रजापतिप्रेतां प्रेतां भगवान् प्रजापतिः शाम्यन्त घोराणि शाम्यन्त पापान् शाम्यन्त्वा इदेह शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्त घोराणि शाम्यन्त पापान् शाम्यन्त्वा इदेह शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्त घोराणि शाम्यन्त पापान् शाम्यन्त्वा इदेह शुभानि वर्धन्तां वर्धन्तां शुभानि ॐ मतो देवाः वन्दनतो विष्णुचक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुचक्रमे त्रयधानदेवतं समूढमस्य वागुंसरे त्रीणिपदाविचक्रमे विष्णुगोपादाभ्यः ततो धर्माणि धारयन्नि विष्णोः कर्माणि पश्यतो आवृतानि पश्यसि इन्द्रस्य युज्यसखाः तद्विष्णोः परमं पदं सदा पश्यन्ति सूर्यः दिवि वचक्षुराततं तद्व्यप्रासो वन्यवोजार्ध्रवागुं तत्सविन्दते विष्णोर्यत्परमं पदं द्रविणोदा द्रविणशस्त्रस्य द्रविणोदा शिरस्य प्रयुंसते द्रविणोदा वीरवद्विषण्णो द्रविणोधारास्ते दीर्घमायुः यत्पुण्यं नक्षत्रं तद्वट्करुवितोपविशं यदा वै सूर्यपतति अथ नक्षत्रं नैति यावत् तत् सूर्यागच्छेति तदहन्यं पश्येति तावत् गुरुविदत्कारी स्यात् पुण्याः यभुकुरुते ॐ भूः अतिवरोक्तनिष्ठायां स्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलपरिदिपरिस्नाश्रभवत्तन्त्रपरिदत्तं शान्ततं स पुण्यावाचकर्मणि पुण्याहं ब्रवन्तो ब्रवन्तु पुण्यां कर्मणोऽस्तु करुणा पुण्यां ब्रवन्तो ब्रवन्तु पुण्यां कर्मणोऽस्तु करुणा पुण्यां ब्रवन्तो ब्रवन्तु पुण्यां कर्मणोऽस्तु स्वस्तिनीन्द्रार्धस्वास्त्रः पूषा श्वेदाः स्वस्तिनस्तार्क्ष्वारिष्टनेमि स्वस्तिना बृहस्पतिः ददातु ॐ भूः अतिपुरोक्तनिष्ठायां स्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलपरिदिपरिस्नादि सर्वोपतन्त्रपशुतत्वं शान्तत्वं समन्यावाचकर्मणि स्वस्तिं ब्रवन्तो ब्रवन्तु कर्मणे स्वस्ति कर्मणा स्वस्तिं ब्रवन्तो ब्रवन्तु कर्मणे स्वस्ति कर्मणा स्वस्तिं ब्रवन्तो ब्रवन्तु कर्मणे स्वस्ति वृद्ध्या स्वाभ्येन संसद्यां तरं देवं मित्रधेयन्नोऽस्तु
अनुराधान् हविषा वृद्धयन्तः शतञ्जीवें सदस्वीराः ओं भूः अद्य पुरोक्तङ्गुणविशेषमिष्टायामस्यां सुतरश्रीवदाज्ञावत्किनवस्त्रनारायणपितत्वं श्री श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थाण्डिलपदिवैरस्ना सर्वावतन्त्रवशत्वं शान्तत्वं स्वपुण्यावाचकर्मणि वृद्धिं भ्रवन्तो कर्मरुद्धतां कर्मणवृद्धिं भ्रवन्तो कर्मरुद्धतां कर्मणवृद्धिं भ्रवन्तो कर्मरुद्धतां वृद्धिः समृद्धिः पुण्या समृद्धिः आपोहिष्ठामय भोस्तान ऊर्जेदादनां मेहरणाय चक्षुषे योपस्वदमारदस्तस्य वार्यतेन उषतीरिव मात्रः तस्मारङ्गमावो यशिक्ष्याय जन्मतः आपो जनेधा जनः हिरण्यवर्णाश्च पावकायास् जातः कस्य भोजात् चन्द्रः अग्नेयागर्भं दद्रे विरूपास्तानाभसग्स्याना भवन्तु पवमानस्तोर्जुनः पवित्रेण विचर्षिणिः यः पोता समनात्मा पुनन्तमादेवजनाः पुनन्तमनवोधिया पुनन्तविश्वायवः जातवेदः पवित्रवते पवित्रेण पुनाहिमा शुक्रेण देवदिद्यते अग्ने कृत्वा कृतगुम्रणुं यत्ते पवित्रमक्षुषि अग्ने विततमन्तरा ब्रह्मतेन मुनीमहे भाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वी स्तनुवा वितपृष्टाः ते आमदन्तस्तमाज्येषु वयग्स्यामतेवरीणां वैश्वानुरोरसुभिर्मा पुनातु वातः प्राणेन शिरामया भूः ध्यावा पृथिवी पैसापयोभिः ऋतावरी यज्ञे मा पुनीतां बृहद्भिस्सुवितस्रुभिः वरिष्ठैर्देवन्वभिः अग्ने दक्षैः पुनाहिमा येन देवा पुनदा येनापो दिव्यङ्कसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषभिः संवृतं नृसं तस्मै सरस्ते दुहे क्षरं सत्परमदोदकं पावमानी स्वस्तिनीः सुदुगाहि पयस्तीः ऋषभिः संवृतोरसः ब्राह्मणे समुदं इदं पावमानेर्दिशन्तनः इमं लोकमधोऽहमं कामान् समर्थयन्तनः देवी देवैः समाभृताः पावमानी स्वस्तिनीः सुदुगाहि कृतश्च्युतः ऋषभिः संवृतोरसः ब्राह्मणे समुदं इदं येन देवाः पवित्रेण आत्मानं प्रदेशः तेन सहस्रधारेण पावमान्यः पुनन्तु मां प्राजापत्यं पवित्रं यतोऽद्यामुखं हिरण्मयं येन ब्रह्मविदावयं पूतं ब्रह्म पुनीमहे इन्द्रस्य निधि सहमाप्नातु सोमस्वस्त्यावृणसमीक्षाः यमो राजाः प्रमणाभिः पुनात्मा जातवेदा मूर्जयन्त्वाप्नातु तच्छंयोरावृणीमहे गातं यज्ञाय गातं यज्ञमते दैवी स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः वोर्धं च गातुभेषजं षण्णोस्तद्पदे षण्चतुष्पदे ॐ शान्तिः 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 प्राचाहान्ति देवार्तुजा मार्जयन्तां दक्षिणाजान्ति स्मासाः पितरा मार्जयन्तां प्रदीक्षान्ति शग्रहाः पशवः मार्जयन्तां उदीच्चान्तिश्चापोषधयो वनस्पतयः मार्जयन्ताम् ऊर्ध्वायामित्यज्ञसंवत्सरो यज्ञपतिर्मार्जयन्तामुधोधराधरे नागेभ्यो मार्जयन्ताम् वास्तोःस्पदे प्रजानि यस्मान् स्वावेशो नमिवो भुवनः यत्ते महे प्रजन्नो षष्ठस्यने तद्पदे सञ्चतुष्पदे वास्तोःस्पदे सग्मया सुंसदा ते सक्षीमहि तैरण्या गातमत्याः आवक्षेमुतयोगे वृण्णो यूयं पातस्तस्तभिस्तदानः अमीवः वास्तोःस्पदे विश्वारूपाण्याभिषन्ने सखा सेवये दिनः अनोरणीयान् महतो महीयानात्मा गुहायां नितोऽस्यन्तोः तमः कथं पश्यति वीतशोको धातुः प्रसादान् महिमानमीशं सप्तः प्राणाः प्रभवन् सप्ताः सप्ताच्च समितः सप्तजिह्वाः सप्त इमे लोकाये सरन्ति प्राणा गुहास्यां निहिताः सप्त सप्ता वृणान्मा सक्सेनान्मा पुनः पाद्याजं सर्पयामि वृणान्मा सक्सेनान्मा यदा भासा गुरोवारं निवेदयामि ताम्बूलं समर्पयामि सुवर्णपुष्पक्षणां समर्पयामि वृणान्मा सक्सेनान्मा यथास्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च
गोत्कर्माङ्गं प्रतिसर देवतापूजाञ्च करिष्ये ओम शुचिवो हव्यामृतशुचि नागं शिवं विनम्यध्वरं शुचिभ्यः ऋतेन सत्यं सापायन् सुजन्मानस्य पावकाः षण्णोन सत्तां दोषार्जतां स्वयं भरगें तें ताय नागराजमावाहयामि सहर्षेषमावाहयामि शेषमावाहयामि अनन्तमावाहयामि प्रसरदेवताभ्यो नमः इदमासनम् इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाच्यं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि हरिः ओम स्वस्ति नः वेदामश्विना भग स्वस्ति देवे निर्नरुणः स्वस्ति पूषां सर्वदादनः स्वस्ति द्यावाः पृथिवी चेतनाः स्वस्तये वायुं बभ्रामहे सौः स्वस्ति भुवनस्यस्पतिः बृहस्पतिं सर्वगणं स्वस्ते स्वस्ति आदित्यासो भवन्तुनः विश्वे देवानो अद्या स्वस्ते वैश्वानरो वसुरग्निः स्वस्ते देवाः वन्द्रिवः स्वस्ते स्वस्ति नो रुद्रः पात्वमसः स्वस्ति मित्रावरुणा स्वस्ति पथ्ये रेवती स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नः इते कृति स्वस्ति बन्धा मनुतिरेम सूर्या चन्द्रमसामिव पुनथताघ्नता जानता सङ्गमेमहि स्वस्ते नन्दार्क्षमृष्टनेमिं महद्भूतं वायुसं देवतानाम् असुरघ्नमिन्द्रासकं समत्सु बृहद्यसो नाभिं वारुहेम अम्हों चामाङ्गिरा सञ्जयञ्च स्वस्त्याः त्रेयं मनसा दाक्षं प्रेतपाणिशरणं प्रपद्ये स्वस्वं बाधे स्वभयन्नोऽस्तु शुभगं शुभम्
जयन्तमयान् हव्याकूति सत्यामनुसोमेऽस्तु येनो मानिगाहं कथमच्चनाहं विश्वे देवासो अधिवोचतामि उद्धन्यमानमस्यामि ध्यां पाप्मानं भजमानस्यन्तु शिवानः सन्तः परिदश्यस्य सन्ना माता पृथिवीताकसाता ओदहदरेण अष्टाबन्धकं रचनाविदहरम्येण देवासो जन्यविष्क्रियाः जातवेद भुवनश्रेतैहिंससपसर्जनिष्यते अग्निमश्वत्थादेव्यवागं शमीगर्भाजनव्याभूः कृतःपदीका कृतयोन्नग्नि कृतैः समिद्धागतमस्यान्नं कृतः पुषस्ता सविता भवन्ति कृतं श्रिया यक्षदेवान् आयुर्दाः अग्नेः विशोषाणो पुत्रवृक्षदादिमम् उपावरोह जातवेदः पुनस्तं देवेभ्यो व्यम्बन प्रजानन् आयुःप्रयागमरेमस्मादेशस्त्रदीदेणोदरोणे अग्नायाहिविते गृणानो वेदाते निहोता सत्सविऋषि तत्सवितुर्वरेण्यम्बर्गो देवस्तिमिः ध्येयो न प्रचोदयादे ऐतेन मन्यस्वा नुतेन मन्यस्वा सरस्तेन मन्यस्वा देवदप्रसुवा ब्रह्मजज्ञानं ब्रह्मप्रसादिमस्त्र वेनावः सबुद्ध्या उपमासुविष्टा सस्योन्मदस्यवः ब्रह्माण्डमावाहयामि प्रजातिमावाहयामि पितामहमावाहयामि हिरण्यगर्भावाहयामि ब्रह्मस्येदमासनं सोमो धेनुं सोमर्वन्तमानं सोमो वीरं कर्मणं दातु साधन्यं त्रिगं सभेयं त्रिस्राणं ददा तस्मै सोमावाहयामि यज्ञाङ्गमावाहयामि इन्दमावाहयामि चन्द्रमावाहयामि सोमस्येदमासनं ब्रह्मन् प्रोक्षिष्यामि रथयज्ञं देवतावृते तन्नागसृष्टेजमानोऽस्तु सप्तर्षीणागं सुतां मित्रलगस्तत्रेमं यज्ञं यजमांशदेः ॐ प्रोक्ष सोमप्रोक्षिष्यामि प्रोक्षयज्ञं देवतावृते तन्नागसृष्टेजमानोऽस्तु सप्तर्षीणागं सुतां मित्रलगस्तत्रेमं यज्ञं यजमांशदेः ॐ प्रोक्ष पवित्रेस्थ वैष्णव्येस्थ अग्नेस्थ वायुभूतेस्थ विष्णुर्मनसाभूतेस्थ यज्ञस्वावनेस्थ परशुरश पवित्रेस्थ वैष्णव्यो देवदेवतमनाथचित्रेण पवित्रेण प्रोक्षितास्थ विष्णवे नमः विष्णोऽस्तु पोषि विष्णोऽस्तु पोषि दत्तान् देवेभ्यः विष्णोऽस्तु पोषि श्रुतासि घृतासि ध्रुवासि तारुणासि वानस्पत्यो देवेभ्यः सन्दस्व ब्रह्मण्णपः प्रणेष्यामि यजमानमातमिच्छा प्रणययज्ञं देवतावृते तन्नागसृष्टे यजमानोऽस्तु सप्तर्षीणागं सुतां मित्रलगस्तत्रिमं यज्ञं यजमांशदेः ॐ प्रणय सोमापः प्रणेष्यामि यजमानमातमिच्छा प्रणययज्ञं देवतावृते तन्नागसृष्टे यजमानोऽस्तु सप्तर्षीणागं सुतां मित्रलगस्तत्रिमं यज्ञं यजमांशदेः ॐ प्रणय को वः प्रणयतु स वः प्रणयत्वापो देवी प्रणयानि यज्ञगं सगं साधयन्तनः इदं वदन्ति कृतपुष्टावदाय सहस्रपोषं यजमान्यञ्चदीः को वो विनक्तु स वो विनक्तु संयन्तान् देवऋषः पात्रान् देवेज्यैः दक्षप्रदो ब्राह्मण तीर्थेन प्रजातिमावाहयामि ब्रह्माण्डमावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निसोममावाहयामि प्रजातिमावाहयामि ब्रह्माण्डमावाहयामि इन्द्रमावाहयामि वसूनावाहयामि मरुतमावाहयामि रुद्राणावाहयामि अपपस्पृश्य ओं श्री महाविष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि अश्विनामावाहयामि भूषणमावाहयामि कक्षमावाहयामि कक्षदेवोत्सवमावाहयामि अवपासने यज्ञमावाहयामि यज्ञेदैश्वान् देवानावाहयामि सर्वदेवानावाहयामि आज्यभागे प्रजातिष्ठनभाम् इन्द्रायष्ठनभाम् अग्नेष्ठनभाम् सोमायष्ठनभामि अग्नेष्ठनभाम् सोमायष्ठनभाम् अग्निसोमाहाभ्याण्डष्ठनभामि प्रजापतेष्ठनभाम् ब्रह्मणेष्ठनभाम् इन्द्रायष्ठनभाम् वसुभ्याष्ठनभामि मरुद्भ्याष्ठनभामि रुद्रेभ्याष्ठनभामि अपोपस्पृश्य ओं श्री महाविष्णुवेष्ठनभामि मित्रायष्ठनभामि वरुणायष्ठनभामि आदित्येभ्याष्ठनभामि सुभ्याण्डष्ठनभामि पूष्णेष्ठनभामि कक्षायष्ठनभामि सोमायष्ठनभामि अववासने यज्ञायष्ठनभामि यज्ञदिष्वेभ्यो देवेभ्याष्ठनभामि सर्वदेवेभ्याष्ठनभामि आज्यं त्रिपतिश्रियामि शरं त्रिपतिश्रियामि अग्ने ज्योतिषि समिति स्वाहा अमृतं सुवारणमसि अन्ततं वृक्ष अन्तर्धारादयः प्रतिष्ठा प्रतिष्ठारादयः चिक्पतिस्थापना तच्छिद्रेण पवित्रेण वसोत्सुरसरस्वै स्वाहा वाक्पतिस्थापना तच्छिद्रेण पवित्रेण वसोत्सुरसरस्वै स्वाहा देवस्तास्पदापना तच्छिद्रेण पवित्रेण वसोत्सुरसरस्वै स्वाहा करसम्पूर्णा वा समिधा गृहीत्वा मूलाग्राभ्यं तस्पर्शयित्वा अध्यक्षाम् अक्षताम् आज्ञां वरुणाय नमः वायुवे नमः कुबेराय नमः ईशानाय नमः ब्रह्मणे नमः सोमाय नमः अग्ने नमः जातवेदसे नमः सहोदसे नमः वरप्रसे नमः पंक्तिरासे नमः सर्पणे नमः
వైశ్వానరాణ్మ అగ్నిపురుషాణ్మ ఇదేన్మన్యస్వ అనుమతేన్మన్యస్వ సరస్తేన్మన్యస్వ దేవసవిధప్రసవ షష్ఠశతసహస్రాः నితమక్షమర్భదమానయ ఐంద్యత్మాత్మాజాద్వేదస్థేనేద్వదేజేద్వదేజాస్మాన్ ప్రజయా పశుబ్రహ్మోత్సేనాన్నాద్యేన సమేదయ अस्मिन् औपासनान्यून्ये ब्रह्मन् संस्थम् आधास्ये आधस्वा समेधे स्वाहा वायुव्यादाग्नेयान्तं प्रजापते स्वाहा निरित्यादिशानान्तं इन्द्राय स्वाहा अग्ने स्वाहा सोमाय स्वाहा अग्निशमाभ्याग स्वाहा प्रजापते स्वाहा इंद्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा औपस्पृश्य ओम श्री महाविष्णवे स्वाहा बृहस्पते स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा अस्भ्याग स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षाय सोमाय स्वाहा औपासने यज्ञाय स्वाहा यज्ञदिष्वेभ्यो देवेभ्य स्वाहा सर्वदेवेभ्य स्वाहा ओम भू स्वाहा ओम भो स्वाहा ओम स्व स्वाहा ओम भूर्भुव स्व स्वाहा ऐते नमः गुस्थाः नमते नमः गुस्थाः सरस्ते नमः गुस्थाः देवदेवताप्रासावी ओम भूः अतिवरोक्तनिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गम् आकार होमान्ते स्वरमन्तरोपरियात न्यूनार्थप्रायश्चित्तं अतो दिवादिविष्णुं मोक्ष्ये इतेन मन्यस्वा अनुमतेन मन्यस्वा सरस्तेन मन्यस्वा देवदेवताप्रसवा ओम अतो देवाः वन्दनतो विष्णुचक्रमे पृथिव्या सप्तधां स्वाहा इदं विष्णुचक्रमे त्रयधान देवतौ तमूढमस्तभागं सरे स्वाहा त्रीणिपदाचक्रमे विष्णुगोपादाभ्यः अतो धर्माणि धारयन् स्वाहा विष्णु कर्माणि वसेतो प्रधानवसुसि इंद्रस्य च सखा स्वाहा तद्विष्णु परमं पदं सदा पश्यन् सूर्यः दिवि वचक्षरादग् स्वाहा तद्विप्रासो वन्यमोजार्ध्रवागं दत्सविन्दते विष्णोर्यत्परमं पदग् स्वाहा ओम भू स्वाहा ओम भो स्वाहा ओम स्व स्वाहा ओम भूर्भुव स्व स्वाहा ऐते नमः गुस्थाः नमते नमः गुस्थाः सरस्ते नमः गुस्थाः देवदेवताप्रासावी దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే కన్నుల నిద్దురదేరా గక్కన మేలుకొని ఉన్నతి మొకాలు చూచేరొకరొకరు కన్నుల నిద్దురదీరా గక్కన మేలుకొని ఉన్నతి ముఖాలు చూచేరొకరొకరు పన్నీరందియరే పావడలు నందియరే పన్నీరందియరే పావడలు నందియరే గన్నల కాళాంజి దగ్గర బట్టరే దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే నగవులు నగుకుంటా నంటున లేచి కూచుండి కొగి కురులు దిద్దేరు ఒకరొకరు
తతితో బాగాలీయరే గగనత్తాలు చూపరే తతితో బాగాలీయరే మొగరుదేర కస్తూరి ఉండలీయరే దేవుడు దేవియునదే తెరదీయరే పూల దండలు తీసి పూలీయరే విద్య కాగిలించుకుంటా సమస్త వేదార్థ విదే విఘ్నసేర్మ శృతిస్మృతి పూర్ణం శాస్త్రకల్లోల సంకులం విష్ణుభక్తిదకం శుద్ధం వందే శ్రీ విఘ్నోర్ణవం అథ భగవతో మహాపురుషస్య శ్రీమదాదినారాయణస్య అచింత్య పరిశక్త్యా భ్రమాణస్య మహాజలౌఘస్య మధ్యే పరిభ్రమణానాం అనేక కోటి బ్రహ్మాండానాం జగతమే పృథివ్యత్తేజ వాయువాకాశాహంకారమద వ్యక్తాఖ్య సప్తావృణేరావృతే అస్మిన్ మాతి బ్రహ్మాండే ఆధారశక్తి శ్రీవరాహ కూర్మానంతాష్టదిగ్గజోపరి ప్రతిష్ఠితానాం అతల వితల సుతల జల ప్రజల మహాతల సాతల తలాతల సప్తపాతాళాక్ష సప్తలోకానాం బుర్ధవాగి భూలోక భువర్లోక సమర్లోక మహర్లోక జనోలోక తపోలోక సప్తలోకాఖ్య షల్లోకానాం అధోభాగే మహానాళాయమానస్య ఫణిరాజస్య శేషస్య సహస్ర ఫణామణిమండలమండితే ఐరావత పుండరీక వామన కుముదాంజన పుష్పదంత సార్వభౌమ సుప్రదీకాఖ్యాష్టదిగ్దండి శృండాదండోత్తంబితే అమరావతి తేజావతి సంయమనీ రక్షావతి సింధుమతి గంధవత్యలకావతి యశోవతి ఇత్యష్టదేవ భ్రీ విరాజితే ఇంద్రాగ్ని యమనిరుత్య వరుణవాయు కుబేరీశానాఖ్య అష్టలోక బాలక పరిపాలితే లోకాలోక జలవలైతే లవణేక్షుసరా సర్పితతి క్షీరశుద్ధారికాఖ్య సప్తార్ణవ ప్రవృతే జంబూ ప్లక్షకుచక్రవంచ సగతాన్మళి పుష్కరాగాఖ్య సప్తద్వీపద్వీపతి మాహేంద్రమళయ సహ్యదృక్తమదృక్తమద్విందపర్యాత్రాఖ్య సప్తకుల పర్వత విరాజితే భారత కింపురుషహారీళావతభద్రాశ్వకేతు కపాలకరమణక కురువర్షాఖ్య నవవర్షాణం మధ్యే భరతవర్షే మహాసరోవరహాకార పంచాశత్కోటియోజన విస్తీర్ణ భూమండలే లక్షయోజన విస్తీర్ణ జంబోద్వీపే దండకారణ్యే ప్రజాపతి క్షేత్రే కర్మభూమౌ అవంతి కురుక్షేత్రాది సమభూమధ్యరేఖాయాः పూర్వదిగ్భాగే శ్రీ ఆదివరాహ క్షేత్రే మమ అనేక జన్మసు ఇహ జన్మని చ ఏతక్షణపర్యంతం బాల్య యౌవన కౌమారవార్ధికేషు రహస్య ప్రకాశే చ ఆవృత్త అనావృత్త మహాపాతకాది సమస్త దురితక్షయార్థం దశపూర్వేషాం దశాపరేషాం మత్వంశానాం మాతృవంశానాం సర్వేషాం పితॄణాం కుంభీపాకలోహితదామాసంగాతవ కాళసూత్రాది విదేభ్యో మహాఘోరేభ్యో నరకేభ్యః ఉత్తీర్య తలే సూర్యమండలపర్యంతం కతరాశీర్వసహస్రావసానే ఏకైకతిలావర్షక్రమేణ సర్వరాశ్వసంహితకాలే నేరులోకే నివాసిద్ధ్యర్థం త్రీణీకృతాగ్నిష్టామత్రాప్తాత్తర్యామ శాంతవనవాజవేయ పౌండరీకాశ్వమేధారి శతక్కద పుణ్యఫలావాప్త్యర్థం ఆమోద ప్రమోద సమ్మోద వైకుంఠాఖ్యలోకేషు సాలోక్య సారూప్య సామీప్య సాయుజ్య చతుర్విధ మోక్షఫల సిద్ధార్థం పరవ్యూహ అంతర్యామి అర్చావతార స్వరూపరౌణై భృగ్వాదిభిర్మన్వాది విశిష్టాదిత్యగృహ కన్యాదానకల్పోక్త కన్యాదాన మహాదానం కరిష్యే అస్త శ్రీమదాది నారాయణస్య అనేక కోటి బ్రహ్మాండ నాయకస్య అనంత కళ్యాణ గుణగణగాంభీర్యస్య దివ్యమంగళ విగ్రహస్య శంఖచక్రకరా పద్మాంకిత కోటి సూర్య ప్రకాశకస్య శ్రీమదో వైకుంఠ నాయకస్య శ్రీమద్వైఖానస ఆగమోక్త ప్రకారేణ ఆంగీరద భారహస్పత్య భారద్వాజ త్రయార్షేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య పరవ్యూహవంతర్యామి అర్చావతారూపస్య శ్రీ మహావిష్ణోః పరబ్రహ్మణో నప్త్రే ఆంగీరద భారహస్పత్య భారద్వాజ త్రయార్షేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య
జగత్కారణభూతస్య మూఢప్రకృతి స్వకీయమానస్య త్రిగుణాత్మకస్య గుణత్రయకర్మణో ఖ్యాతివశాది ఉత్పత్తిస్థితిలే కారణభూతస్య శ్రీమహావిష్ణోः పరవాసుదేవశర్మణः పౌత్రాయ ఆంగీరద బృహస్పత్య భారద్వాజ త్రయార్షేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య సమస్త దేవతాగణ నికుట మకుట మణిగణ విజృంభిత పాదారవిందస్య శ్రీమహావిష్ణోः ఆదినారాయణశరణः పుత్రాయ ఆంగీరద బృహస్పత్య భారద్వాజ త్రయార్షేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవాయ భక్తలోక పరిపాలనాయ కిరీటహార కేయూర దివ్యాభరణ భూషితాయ కౌస్తుభాలంకృతాయ దివ్యపీతాంబరధరాయ నిజావతారాయ స్వర్ణగరుడవాహనారూఢాయ అచింత్య దివ్యాద్భుత నిత్యయవ్వన స్వభావలావణ్య తేజోరత్నాకరాయ అఖిల శాఖాధ్యాయినో శ్రవణ నక్షత్రే మకర రాసు జాతాయ శ్రీ శ్రీనివాస స్వామి పరబ్రహ్మణే వరాయ ఋగ్యజుస్సామధర్వణ సకల వేదాధ్యాయిని కాశ్యప అవత్సారణైధ్రత్రయార్షే ప్రరాణిత కాశ్యపగోత్రోద్భవీం సర్వాలంకారవతీం సురాంగనా సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోः అత్యంత సౌందర్యవతీం శ్యామలాంగీం ఉత్తరఫల్గుని నక్షత్రే కన్యారాసు జాతాయాం శ్రీ శ్రీదేవి నామ్నీం ఇమాం కన్యాం రుణీత్వమే దాస్యామి ఋగ్యజస్సామధర్వణ సకల వేదాధ్యాయినీం కాశ్యపవత్సారణైధ్రత్రయార్షే ప్రరాణిత కాశ్యపగోత్రోద్భవీం సర్వాలంకారవతీం సురాంగనా సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోः అత్యంత మనోహరీం కశ్యప ప్రజాపతేః సంకల్పతనయాం కాశ్యపీం రేవతి నక్షత్రే మీనరాసు జాతాయాం శ్రీ భూదేవి నామ్నీం ఇమాం కన్యాం రుణీత్వమే దాస్యామి కన్యాం కనకసంపన్నాం కనకాభరణయుతాం దాస్యాం విష్ణువే తుభ్యం బ్రహ్మలోకం జిగీర్ష్య తాలంకదాం మాం సాధ్వీం సుశీలాయ సుమేధసే ప్రేతోహం ప్రయచ్ఛామి సర్వకామ్యార్థసిద్ధయే విశ్వంభరా విశ్వరూపా సాద్గుణ సర్వదేవతాః ఇమాం కన్యాం ప్రదాస్యామి ప్రీణాతు కమలాపతి కన్యాదానసముహూర్తోऽस्ति భవంతో మహాంతో న గృహ్ణन्तు సుముహూర్తోऽस्तु
गुरुता अथा सीता सावित्री सुमङ्गलीर्यं मधुरिमागं समेधपश्यता सौभाग्यमत्वे दत्तायादा संविपरेतना प्रिये जातः श्रिया निर्याय श्रियम्बजो चतुर्भ्यो दाति श्रियम्बसानामृतत्तमायन् भवन्ति सत्या समिधां दद्रौ माङ्गल्यं तन्तनानेन लोकरक्षणहेतवे कंठे भद्रामि शपगे रक्षत्वं भुवनत्रयं श्रीदेव्यै नमः माङ्गल्यधारणसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु प्रजापतिस्त्वमुखं राजानमसृजत तन्त्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुत अथा सीता सावित्री सुमङ्गलीर्यं मधुरिमागं समेतपश्यत सौभाग्यमत्वै दत्त्वा जातास्तं विपरेतना मेधिनी देवी वसुन्धरा स्यात्सुधा देवी वासवी ब्रह्मवर्चसः पितॄणां सर्वत्रं चक्षुर्मणः भूदेव्यै नमः माङ्गल्यधारणसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु వెలయుని కళ్యాణ వేదిగా వెలయుని కళ్యాణ వేదిగా మతి నుండి కలికి జౌవనపు యాగము చేసినతడు వెలయుని కళ్యాణ వేదిగా మతి నుండి కలికి జౌవనపు యాగము చేసినతడు వెలయుని కళ్యాణ వేదిగా మతి నుండి కలికి జౌవనపు యాగము చేసినతడు నెలకొన్న విరహాగ్ని నిండా బోసి మలయుని నాభి హోమపు గుండములను నెలకొన్న విరహాగ్ని నిండా మోసి పొలయుని నిట్టూరు పుల విసరుచును పొలయుని నిట్టూరు పుల విసరుచును ఒలుకు చెమటల నాహుతి ఓసెనతడు పొలయుని నిట్టూరు పుల విసరుచును ఒలుకు చెమటల నాహుతి ఓసినతడు వెలయుని కళ్యాణ వేదిగా మతి నుండి కలికి జౌవనపు యాగము చేసినతడు కదిసి నీనెన్నడిని గగనమునందు పొదలిన యారని
स्वाहा स्तेजमानो विर्भि अहेडमानो वर्णे हवोद्रियं समानाय प्रमोषि स्वाहा तन्नाग्ने वरुणस्य विद्वान् देवस्य डवया श्रेष्ठाः यजुष्ठा वन्यतमस्सो जानो विश्वाद्वेषागं च प्रमुत्य स्वाहा तत्तन्नाग्ने मो भवति नेदस्यास्यावसव्यष्टौ अवयक्षणो वर्णमृदानो विहिमृडिगं सुहोणयति स्वाहा तमग्ने अयास्त्यासन्मनसायतः अयासन् हव्यमूषे यानो देहि वेजग् स्वाहा ओम भू स्वाहा ओम भू स्वाहा ओम स्व स्वाहा ओम भूर्भुव स्व स्वाहा ऐते नमगस्थाः नमते नमगस्थाः सरस्ते नमगस्थाः देवताः प्रासावीः ओम भूः अतपुरोक्तिष्ठायां स्यां श्रीनिवासस्वामिनः वैवाहिकोत्सर्माङ्गं लाजहोमं होष्ये ऐते नमने स्वा नमते नमने स्वा सरस्ते नमने स्वा देवदेवताः प्रसवाम् इमां लाजान्ति आज्यमभिगार्याम् इमां लाजानापामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरनुमन्यताम् यन्नारिवब्रूते अग्नौ लाजानापन्ति दीर्घायुरस्तरेपतिरेधन्ताम् ज्ञातयो मम स्वाहाः उदायसा स्वायुषोदहदीनागमसेनोत्तर्जन्यस्य शुष्मेणो दस्तामृतागम् अनु विश्वावदत्तया वयं धारावधन्या इव अतिगाहे महेद्विषाः इमां लाजानापामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरनुमन्यताम् यन्नार्युपब्रूते अग्नौ लाजानापन्ति दीर्घायुरस्तरेपतिरेधन्ताम् ज्ञातयो मम स्वाहाः उदाजुषा स्वायुषोदहदीनागमसेनोत्तर्जन्यस्य शुष्मेणो दस्तामृतागम् अनु विश्वावदत्तया वयं धारावधन्या इव अतिगाहे महेद्विषाः इमां लाजानापामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरनुमन्यताम् यन्नार्युपब्रूते अग्नौ लाजानापन्ति दीर्घायुरस्तरेपतिरेधन्ताम् ज्ञातयो मम स्वाहाः उदायुषा स्वायुषोदहदीनागमसेनोत्तर्जन्यस्य शुष्मेणो दस्तामृतागम् अनु विश्वावदत्तया वयं धारावधन्या इव अतिगाहे महेद्विषाः ओम भू स्वाहा ओम भू स्वाहा ओम स्व स्वाहा ओम भूर्भुव स्व स्वाहा ऐते नमगस्थाः नमते नमगस्थाः सरस्ते नमगस्थाः देवसविताः प्रासावीः ओम भूवतिविरक्तिष्ठायां स्यां श्रीनिवासस्वामिनः वैवाहिकोत्सर्माङ्गं लाजहोमान्ते सर्वमन्त्रपर्यादरणात् प्रायश्चार्थम् अतो देवाय वैष्णुं होष्ये ऐते नमने स्वा नमते नमने स्वा सरस्वते नमने स्वा देवसविताः प्रसवाम् ओम अतो देवाः मन्त्रदौष्णक्रमे दिव्या सप्तधां स्वाहा इदं विष्णुचक्रमे त्रेदान देवतं समो नमस्वां श्रेय स्वाहा त्रीणिपदाब्जक्रमे विष्णुगोपादाभ्यः ततो धर्मान् धारयन् स्वाहा विष्णोः कर्माणि वसेतोः वृदान् वसुषे इन्द्रस्य सखा स्वाहा तद्विष्णोः परमं पदं सदा संसूर्यः दिवि वचक्षरादग् स्वाहा तद्विप्रासो वन्यवोजार्ध्रुवागं तत्सविन्दते विष्णोर्जत्परमं पदग् स्वाहा ओम भू स्वाहा ओम भू स्वाहा ओम स्व स्वाहा ओम भूर्भुव स्व स्वाहा ऐते नमगस्थाः नमते नमगस्थाः सरस्ते नमगस्थाः देवताः प्रासावीः ओम भूः अतिपुरोक्तिष्ठायां स्यां श्रीनिवासस्वामिनः वैवाहिकोत्सर्माङ्गं कर्मसाफलयुक्तं पृष्ठातन्त्रं करिष्ये ऐते नमने स्वा नमते नमने स्वा सरस्ते नमने स्वा देवसविताः प्रसवाम् यतस्य कर्मणोऽतीतमिद्यानं महाग्रमग्निस्य सृष्टार्थं करोतु स्वाहा अग्नेः सृष्टगते सुतावतातैनां कामानागसमुद्रित्रे स्वाहा अग्नेय स्वाहा अग्ने नादाय स्वाहा अग्ने नमदे स्वाहा प्रजापते स्वाहा इंद्राय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा सर्वाभ्यो देवताभ्यः स्वाहा सर्वत्रैवादिष्टं सर्वत्रैवानाष्टं देवतमस्मै स्वाहा अग्नेः सृष्टगते स्वाहा वास्तुपदे नमः वास्तुपदे स्वाहा यन्मात्मनमिन्दाभूदग्निस्तत्पुनरः जातवेदावचस्य स्वाहा पुनरग्निश्चक्षुरात्मनिन्द्रो बृहस्पतिः पुनर्म्यश्वाज्वं चक्षात्मक्षो स्वाहा इष्टेभ्यः स्वाहा वशिष्ठेभ्यः स्वाहा बेजन्दृष्टैः स्वाहा निष्कृत्यैः स्वाहा द्योराध्यैः स्वाहा देवीभ्यः स्वाहा तनूभ्यः स्वाहा रुद्ध्यैः स्वाहा समृद्ध्यैः स्वाहा सर्वसमृद्ध्यैः स्वाहा आश्रावितमत्याश्रावितं षट्कुतमतिनोक्तं यज्ञे अतिरिक्तं कर्मणो यच्छेन्नमग्नः पर्वाणि
प्रतिनियत कल्पयन् स्वाहा देवान् स्वाहा यथोश्च धीमहि स्वाहा समिदसि तेजोसि तेजोमय देहि स्वाहा यमस्य धीमे मृत्योर्मे पाहि स्वाहा सूर्यस्य धीमे चक्षुर्मे पाहि स्वाहा सोमस्य धीमे चित्तं मे पाहि स्वाहा वायोर्धीमे प्राणान् मे पाहि स्वाहा ब्रह्मणो धीमे बुद्धिं मे पाहि स्वाहा सप्तदे अग्ने समिद सप्तहिवा सप्तश सप्ताम प्रियाणि सप्तहोत्राः सप्तात्वा इति सप्तयोनिरावृण स्वागतेन स्वाहा अग्निर्भुक्तं वेदिर्भुक्तं देवर्भुक्तं बुद्धिर्भुक्तं ओषधि वनस्पतिगन्धर्वास्य भुक्तं अग्निर्जीर्णं वेदजीर्णं द्योर्जीर्णं पृथिवीजीर्णं ओषधि वनस्पतिगन्धर्वास्य जीर्णं समन्तां भविष्यावतेन समादित्यैर्वशविसम्मर्तिः समिन्द्रेण विश्वेभिर्देवेभिरन्तां दिव्यं नभो गच्छतु यत्स्वाहा सप्तते अग्ने समिद सप्तविश्वा सप्तर्य सप्ताम प्रियाणि सप्तहोत्राः सप्तात्वा इति सप्तयोनिरावृण स्वागतेन स्वाहा अग्निस्त्रिपदो वेदस्त्रिपदो द्योस्त्रिपदो पृथिवीस्त्रिपदो ब्रह्माद्यास्त्रिप्यन्ताम् ओषधि वनस्पतिगन्धर्वास्य तृप्यन्तां यदक्षप्रदामः प्रदामः साक्ष्यमस्तृप्यन्तां तेन गुस्थाः तस्तेन गुस्था देवदप्रासाभिः पवित्रमसि पवित्रं मे भूयात् स्वाहा पूर्णमसि पूर्णं मे भूयात् स्वाहा सन्मे भूयात् स्वाहा राजाः देवार्तुजो मार्जयन्ताम् विष्णु सदनमसि पश्चिमता विष्णु सदनमसि प्राच्यां विष्णु सदनमसि सर्वाण्यान् समोष्य ग्रन्थिं विसृज्य अद्भिः प्रोक्ष आप्यायन्त्वामिति जुहोति आप्यायन्त्वामा बवोषधयो मरुदां प्रषधयश्च दिवं गच्छ स्वाहा शुद्ध्यन्तां देवसदनं शुद्ध्यन्तां देवसदनं भूतिस्माते लभते नित्यकं सर्वयज्ञकृतं भवेत् अग्निमारुतियोद्धूतिः आदित्य सोमो नमः त्र्यायुषं जमदग्ने कश्यपस्य त्र्यायुषं त्रिदेवानां त्र्यायुषं तन्मे अस्तु त्र्यायुषम् दीर्घायत्वाय बलाय शताय शतं च वर्षे त्र्यायुषम् आपोहिष्टामयो भोस्तानं ऊर्जेदातना मेरणाय दिक्ते सप्तकाले देनः हरस्ते भूयासं मयि मेधां मयि प्रियां मयि अग्निस्तेजो दातु मयि मेधां मयि प्रियां मयि इन्द्रियं ददातु मयि मेधां मयि प्रियां मयि सूर्यो ध्राजो दातु योक्षसूर्यं दृशे योजगान् महतो नमः दुर्गाय मानसमध्या समाभ्यवरोय दाक्षसूर्योय प्रसन्नमनसाप्नातु कायेन वाचां तेन्द्रीर्वारुद्यात्नावाते पतिस्वात्मरं यत्सकम्बरस्मै श्रीमन्नारायणाय समर्पयामि ब्रह्मणे नमः सोमाय नमः सर्वं श्रीभुनीलासमे श्रीनिवासार्पणमस्तु।
తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. సిగ్గుబడి పెండ్లి కూతురు, పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడిగిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि. हरे वेङ्कटेश प्रसीद प्रसीद. प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ.